नमो भगवते वासुदेवाय। अथ सप्तचत्वारिंशोऽध्यायः। श्रीशुक उवाच। तं वीक्ष्य कृष्णानुचरं व्रजस्त्रियः प्रलम्ब्य बाहुं नवकञ्जलोचनं पीताम्बरं पुष्करमालिनं लसन् मुखारविन्दं मणिमृष्टिकुण्डलम् शुचिस्मिताः कोऽयमपि च दर्शिनः कुतश्च कस्याच्युत वेशभूषणः इति स्म सर्वाः परिबभ्रुरुत्सुकास्तमुत्तमश्लोके पदाम्बुजाश्रयम् तं प्रश्रयेणावनिताः सुसत्कृतं सव्रीडहासे क्षणसोनृतादिभिः रहस्यप्रच्छन्नुपविष्टमासने विज्ञाय सन्देशे हरं रमापतेः जानीमस्त्वां यदुपतेः पार्षदं समुपागतं भद्रेह प्रेषितः पित्रोर्भवान् प्रियचिकीर्षया अन्यथा गोव्रजे तस्य स्मरणीयं च चक्ष्महे स्नेहानुबन्धो बन्धूनां मुनेरपि सुदुस्त्यजः अन्ये स्वर्थकृता मैत्री यावदर्थविडम्बिनं पुंभिः स्त्रीषु कृता यद्वत् सुमनस्वे वसट्पदैः निस्वं त्यजन्ति गणिका अकल्पं नृपतिं प्रजाः अधीतविद्या आचार्य मृत्युजो दत्त दक्षिणम् खगावीतफलं वृक्षं भुक्त्वा चातिथयो गृहं दग्धं मृगास्तथारण्यं जारो भुक्त्वा रतां स्त्रियम् इति गोप्यो हि गोविन्दो गतवाक्कायमानसाः कृष्णदूते व्रजं याते उद्धवे त्यक्तलौकिकाः गायन्त्यः प्रियकर्माणि रुदत्यश्च गतह्रियः तस्य संस्मृत्य संस्मृत्य यानि कैशोरबाल्ययोः काचित् मधुकरं दृष्ट्वा ध्यायन्ति कृष्णसङ्गमं प्रियप्रस्थापितं दूतं कल्पयित्वेदमब्रवीत्। मधुपकितवे बन्धुमास्पृशाङ्घ्रिं सपत्न्याः कुचविलुलितमाला कुङ्कुमस्मश्रुभिर्नः वहतु मधुपतिस्तन्मानिनीनां प्रसादं यदु सदसि विडम्ब्यं यस्य दूतस्त्वमीद्रक् सकृदधर सुधां स्वां मोहिनीं पाययित्वा सुमनस इव सत्यस्तत्यजेस्मान् भवादिक् परिचरति कथं तत्पादपद्मं तु पद्मा ह्यपिवत ह्यतचेता उत्तमश्लोके जल्पैः किमिह बहु सडङ्घ्रिगायसि त्वं यदूना मधिपतिमग्रहाणमग्रतो नः पुराणं विजय सखि सखीनां गीयतां तत् प्रसङ्गः क्षपित कुचिरुजस्ति कल्पयन्ति इष्टमिष्टाः दिवि भुवि चरसायां कः स्त्रियस्तदुरापाः कपटिरुचिरहासभ्रूविजृम्भस्य याः स्युः चरणरज उपास्ते यस्य भूते वयं का अपि च कृपणपक्षे युक्तिमश्लोकशब्दः विसृज शिरसि पादं विद्म्यहं चाटुकारैरनुनये विदुषस्तेभ्यति दौत्यैर्मुकुन्दात् स्वकृत इह विसृष्टपत्ये पत्यन्यलोका व्यसृजदकृतचेताः किमिनु सन्धेयमस्मि मृगीयुरिविकपीन्द्रं बिभ्यते लोब्धधैमा प्रियमकृतविरूपां स्त्रीजितः
चरित लीला कर्ण पीयूष विप्रुट सकृत धन विधूते द्वन्द्व धर्मा विनष्टाः सपदि गृहे कुटुम्बं दीनमुत्सृज्य दीना वहव इह विहंग भिक्षुचर्यां चरन्ति। मृतमिव जिहिम व्याहृतं श्रद्दधानाः कुलिकरुतमिवाज्ञाः कृष्णबद्धो हरिण्यः दद्रसुरसकृदे तत्तन्नखस्पैस्य तीव्र स्मररुज उपमन्त्रिन् भर्यतामन्यवार्ता प्रियसख पुनरागाः प्रेयसा प्रेषितः किं वरय किमनुरुन्धे कथमिहास्मान् दुस्त्यजि द्वन्द्वपार्श्वं सततमुरसि सौम्य श्रीर्वधूः साकमास्ते अपि बत मधुपुर्यामार्यपुत्रोऽधुनास्ते स्मरति सपितृगेहान् सौम्य बन्धूंश्च गोपान् क्वचिदपि सकथानः किङ्करीणां गृणीते भुजमगुरु सुगन्धं मूर्ध्न्यधास्यत् कदा नो। अथोद्धवो न सम्यैवं कृष्णदर्शनलालसाः सान्त्वयन् प्रियसन्देशैर्गोपीरिदमभासत। उद्धव्युवाच अहो यूयं स्म पूर्णार्था भवत्यो लोकपूजिताः वासुदेवे भगवती यासामित्यर्पितं मनः दानव्रततपो होम जपस्वाध्याय संयमैः श्रेयोभिर्विविधैश्चान्यैः कृष्णे भक्तिर्हि साध्यते। भगवत्युत्तमश्लोके भवतीभिरनुत्तमा भक्तिः प्रवर्तिता दिष्ट्या मुनीनामपि दुर्लभा। दिष्ट्या पुत्रान् पतीन् देहान् स्वजनान् भवनानि च हित्वा व्रणीत यूयं यत् कृष्णाख्यं पुरुषं परं सर्वात्मभावोऽधिकृतो भवती नामदोक्षजे विरहेण महाभागा महान् मेऽनुग्रहः कृतः श्रूयतां प्रियसन्देशो भवतीनां सुखावहः यमादायागतो भद्रा अहं भर्तुरहस्करः। श्रीभगवानुवाच भवतीनां वियोगो मे नहि सर्वात्मना क्वचित् यथा भूतानि भूतेषु खम्बावग्निर्जलं मही तथाहं च मनः प्राण भूतेन्द्रियगुणाश्रयः आत्मन्येवात्मनात्मानं सृजेऽहन्यनुपालये आत्ममायानुभावेन भूतेन्द्रियगुणात्मना आत्मा ज्ञानमयः शुद्धो व्यतिरिक्तो गुणान्वयः सुसुप्ति स्वप्न जाग्रद्भिर्मायावृत्तिभिरीयते येनेन्द्रियार्थान् ध्यायेत रसा स्वप्नवदुत्थितः तन्निरुन्ध्यादिन्द्रियाणि विनिद्रः प्रत्यपद्यत एतदन्तः समाम्नायो योगः साङ्ख्यं मनीषिणां त्यागस्तपोदमः सत्यं समुद्रान्ता इवापगाः यत्त्वहं भवतीनां वै दूरे वर्ते प्रियोद्रसां मनसः सन्निकर्षार्थं मदनुध्याने काम्यया यथा दूरचरे प्रेष्ठे मन आविश्य वर्तते स्त्रीणां च न तथा चेतः सन्निकृष्टेक्षिगोचरे मय्यावेश्य मनः कृत्स्नं विमुक्ताशेषवृत्ति यत् अनुस्मरन्त्यो मां नित्यमचिरान् मामुपैष्यथ या मया क्रीडता रात्र्यां वनेऽस्मिन् व्रज आस्थिताः अलब्धिरासाः कल्याण्यो मापुर्मद्वीर्यचिन्तया। श्रीशुक उवाच एवं प्रियतमादिष्टो माकर्ण्य व्रजयोषितः ता ऊचुरुद्धवं प्रीतास्तस्सन्देशागतस्मृतिः गोप्य ऊचुः दिष्ट्या हितो हतः कंसो यदूनां सानुगोघकृत् दिष्ट्याप्तैलब्ध सर्वार्थैः कुशल्यास्तिच्युतोऽधुना कच्चिद् गदाग्रजः सौम्य करोति पुर्योषितां प्रीतिं न स्निग्धसव्रीड हासोदारीक्षणार्चितः कथं रतिविशेषज्ञः प्रियश्च वर्योषितां
नानुवध्येत तद्वाक्यैर्विभ्रमश्चानुभाजितः अपि स्मरति नः साधो गोविन्दः प्रस्तुते क्वचित् गोष्ठीमध्ये पुरस्त्रीणां ग्राम्याः स्वैरकथान्तरे ताः किं निशाः स्मरति यासु तदा प्रियाभिर्वृन्दावने कुमुदकुन्द शशाङ्करम्ये रेमे क्वणच्चरणनूपुररासगोष्ठ्या मस्माभिरीडितमनोज्ञकथः कदाचित् अप्येष्यतीह दासार्हस् तप्ताः सुकृतयासु च सञ्जीवयन्नुनो गात्रैर्यथेन्द्रो वनमम्बुदैः कस्मात् कृष्ण इहायाति प्राप्तराज्यो हताहितः नरेन्द्रकन्या उद्वाह्य प्रीतः सर्वसुहद्वृतः किमस्माभिर्वनौकोभिरन्याभिर्वा महात्मनः श्रीपतेराप्तकामस्य क्रियेतार्थः कृतात्मनः परम सौख्यं हि नैरास्यं स्वैर्यप्याह पिङ्गला तच्चानति नाम्नः कृष्णे तथाप्यासा दुरत्यया का उत्सहेत सन्त्युक्तो मुत्तमश्लोकसंविदम् अनिच्छतोऽपि यस्य श्रीरङ्गान्नत्यवते क्वचित् सरिच्छैलवनोद्देशा गावो वेणुरवा इमे सङ्कर्षणसहायेन कृष्णेनाचरिताः प्रभो पुनः पुनः स्मारयन्ति नन्दगोपसुतं बत श्रीनिकेतैस्तत्पदकैर्विस्मर्तुं नैव शक्नुमः गत्या ललितयोदारहासलीलावलोकनैः माध्व्या गिराहतधियः कथं तं विस्मरामहे हे नाथ हे रमानाथ ब्रजनाथार्थिनाशन मग्नमुद्धर गोविन्द गोकुलं ब्रजिनार्णवात् श्रीशुक उवाच ततस्ताः कृष्णसन्देशैर्व्यपेतविरहज्वराः उद्धवं पूजयाञ्चक्रुर्ज्ञात्वात्मानमधोक्षजम् उवास कतिचिन्मासान् गोपीनां विनोदन् शुचः कृष्णलीला कथां गायन् रमयामास गोकुलम् यावन्त्यहानि नन्दस्य व्रजे वात्सीत् स उद्धवः व्रजौकसां क्षणप्रायाण्यासन् कृष्णस्य वार्तया सरिद्वनगिरिद्रोणीर्वीक्षन् कुसुमितान् द्रुमान् कृष्णं संस्मारयन् रेमे हरिदासो व्रजौकसां दृष्ट्वैव मादिगोपीनां कृष्णावेशात्मविक्लवम् उद्धवः परमप्रीतस्तानमस्यन्निदं जगौ एताः परं तनुभृतो भुवि गोपबद्धो गोविन्द एव निखिलात्मनिरूढभावाः वाञ्छन्ति यद्भवभियो मुनयो वयं च किं ब्रह्म जन्म विरनन्ति कथारसस्य क्वैमाः स्त्रियो वनचरीर्व्यभिचारदुष्टाः कृष्णे क्वचैष परमात्मनिरूढभावः नन्वीश्वरो भजतो विदुषोऽपि साक्षात् श्रेयस्तनोत्यगदराजेवोऽपि युक्तः नायं श्रियोऽङ्ग उन्नतान्तरतेः प्रसादः स्वर्योषितां नलिनगन्धरुचां कुतोऽन्याः रासोत्सवेश भुजदण्डगृहीतकण्ठ लब्धासि साम्या उदगात् ब्रजवल्लवीनाम् आसामहो चरणरेणुजुषामहंस्यां वृन्दावने किमपि गुल्मलितौषधीनां यादुस्त्यजं स्वजनमार्यपथं च हित्वा भेजुर्मुकुन्दपदवीं श्रुतिभिर्विमर्ग्याम् या वै श्रियार्चितमजादिभिराप्तकामैः योगेश्वरैरपि यदात्मनिरासगोष्ठ्यां कृष्णस्य तद्भगवतश्चरणारविन्दं न्यस्तस्तनेषु विजहु परिरभ्यतापम् वन्दे नन्दव्रजस्त्रीणां पादरेणुमभीक्षणसः यासां हरिकथोद्गीतं पुनाति भुवनत्रयम् श्रीशुक उवाच अथ गोपीरनुज्ञाप्य यशोदां नन्दमेव च गोपानामन्त्रदाशार्हो यास्यन्नारुरुहे रथम् तं निर्गतं समासाद्य नानूपायनपाणयः नन्दादयोऽनुरागेण प्रावोच्चन्नश्रुलोचनाः मनसो वृत्तयो नः स्युः कृष्णपादाम्बुजाश्रयाः वाचोभिर्ध्यायनीर्नाम्नां कायस्तत्प्रहवडादिषु कर्मभिर्भ्राम्यमाणानां यत्र क्वापीश्वरेच्छया मङ्गलाचरितैर्दानैरतिर्नः कृष्ण ईश्वरे एवं सभाजितो गोपैः कृष्णभक्त्या नराधिप उद्धवः पुनरागच्छन् मथुरां कृष्णपालितां कृष्णाय प्रणिपत्याः भक्त्युद्रेकं व्रजौकसां वसुदेवाय रामाय राज्ञे चोपायनान्यदात्
जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे उद्धवप्रतियाने 47 श्रीकृष्णार्पणमस्तु।